नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणं किष्किन्धाकाण्डम् अष्टमः सर्गः। वालिवधप्रतिज्ञा। परितुष्टस्तु सुग्रीवः तेन वाक्येन वानरः लक्ष्मणस्याग्रतो रामम् इदं वचनमब्रवीत्। सर्वताहमनुग्राह्यः देवतानामसंशयः उपपन्नगुणोपेतः सखायस्य भवान् मम। शक्यं खलु भवेत् राम सहायेन त्वया नघ। सुरराज्यमपि प्राप्तुं स्वराज्यं किं पुनः प्रभो। सोऽहं सभाज्यो बन्धूनां सुहृदां चैव राघव। यस्याग्निसाक्षिकं मित्रं लब्धं राघववंशजम्। अहमप्यनुरूपस्ते वयस्यो ज्ञायसे शनैः। न तु वक्तुं समर्थोऽहं स्वयमात्मगतान् गुणान्। महात्मनां तु भूयिष्ठं त्वद्विदानां कृतात्मनां। निश्चला भवति प्रीतिः धैर्यमात्मवतां वर। रजतं वा सुवर्णं वा वस्त्राण्याभरणानि च अविभक्तानि साधूनाम् अवगच्छन्ति साधवः। आर्यो वापि दरिद्रो वा दुःखितः सुखितोऽपि वा निर्दोषो वा सदोषो वा वयस्य परमागतिः। धनत्यागसुखत्यागः देहत्यागोऽपि वा पुनः वयस्यार्थे प्रवर्तन्ते स्नेहं दृष्ट्वा तथाविधं। तत्तदेत्यब्रवीत् रामः सुग्रीवं प्रियवादिनं। लक्ष्मणस्याग्रतो लक्ष्म्या वासवस्येव धीमतः। ततो रामं स्थितं दृष्ट्वा लक्ष्मणं च महाबलं सुग्रीवः सर्वदक्षक्षुः वने लोलमपातयन्। सददर्श ततः सालम् अविदूरे हरीश्वरः स पुष्पमीषत्पद्रार्यं भ्रमरैरुपशोभितं। तस्यैकां पर्णबहुलां भङ्क्त्वा शाखां सुपुष्पितां सालस्यास्तीर्य सुग्रीवः निशसाद स राघवः। तावासीनौ ततो दृष्ट्वा हनुमानपि लक्ष्मणं सालशाखां समुत्पाद्य विनीतमुपवेशयन्। सुकोपविष्टं रामं तु प्रसन्नमुदधिं यथा फलपुष्पसमाकीर्णे तस्मिन् गिरिवरोत्तमे। ततः प्रकृष्ट सुग्रीवः श्लक्ष्णं मधुरया गिरा उवाच प्रणयाद् रामं हर्षव्याकुलिताक्षरम्। अहं विनिकृतो भ्रात्रा चराम्येष भयार्दितः। ऋष्यमूकं गिरिवरं हृतभार्यसुदुःखितः। सोऽहं त्रस्तो भये मग्नः वसाम्युद्भ्रान्तचेतनः। वालिना निकृतो भ्रात्रा कृतवैरश्च राघव। वालिनो मे भयार्तस्य सर्वलोकाभयङ्कर। ममावित्वम् अनाथस्य प्रसादं कर्तुमर्हसि। एवमुक्तस्तु तेजस्वी धर्मज्ञो धर्मवत्सलः प्रत्युवाच स काकुत्स्थः सुग्रीवं प्रहसन्निव। उपकारफलं मित्रम् अपकारोरिलक्ष्णम् अद्यैव तं हनिष्यामि तव भार्यापहारिणम्। इमे हि मे महावेगाः पत्रिणस्तिग्मतेजसः कार्तिकेयवनोद्भूताः शराहेम विभूषिताः। कङ्कपत्रप्रतिच्छन्नाः महेन्द्राशनिसन्निभाः सुपर्वाणसुदीक्ष्णाग्राः सरोषा इव पन्नगाः। भ्रातृसंज्ञं अमित्रं ते बालिनं कृतकिल्बिषं शरैर्विनिहतं पश्य विकीर्णमिव पर्वतं। राघवस्य वच श्रुत्वा सुग्रीवो वाहिनीपतिः प्रहर्षमतुलं लेभे साधु साध्विधि चाब्रवीन्। रामशोकाभिभूतोऽहं शोकार्तानां भवान् गतिः वयस्य इति कृत्वा हि
त्वय्यहं परिदेवये त्वं हि पाणिप्रदानेन वयस्यो मेऽग्निसाक्षिकं कृतप्राणैर्बहुमतः सत्येनापि शपामि ते वयस्क इति कृत्वा च विस्रब्धं प्रवदाम्यहं दुःखमन्तर्गतं यन्मे मनोहरति नित्यशः एतावदुक्त्वा वचनं बाष्पदूषितलोचनः बाष्पोपहतया वाचा नोचै शक्नोति भाषितुं बाष्पवेगं तु सहसा नदीवेगम् इवागतं धारयामास धैर्येण सुग्रीवो रामसन्निधौ सनिगृह्य तु तं बाष्पं प्रमृज्य नयने शुभे विनिश्वस्य च तेजस्वी राघवं पुनरब्रवीत् पुराहं वालिना राम राज्यास्वादवरोपितः परुषाणि च संश्राव्य निर्धूतोऽस्मि बलीयसां कृता भार्या च मे तेन प्राणेभ्योऽपि गरीयसि सुहृदश्च मदीयाये संयदा बन्धनेषु ते यत्नवां च सुदुष्टात्मा मद्विनाशाय राघव बहुशस्तत्प्रयुक्ता च वानरा निहता मया शङ्कया त्वेतया चेह दृष्ट्वा त्वामपि राघव नोपसर्पाम्यहं भीतः भये सर्वे हि बिभ्यति केवलं हि सहाया मे हनूमत्प्रमुखास्त्विमे अतोऽहं धारयां यद्य प्राणान् कृच्छ्रगदोऽपि सन् ये देहि कपयस्निग्धाः मां रक्षन्ति समन्ततः सह गच्छन्ति गन्धव्ये नित्यं तिष्ठन्ति च स्थिते संक्षेपस्त्वेषते राम किमुक्त्वा विस्तरं हिते समे ज्येष्ठो रिपुर्भ्राता बाली विश्रुतपौरुषः तद्विनाशाद्दि मे दुःखं प्रणष्टं स्यादनन्तरं सुखं मे जीवितं चैव तद्विनाशनिबन्धनम् एष मे रामशोकान्तः शोकार्तेन निवेदितः दुःखितः सुखितो वापि सख्युर्नित्यं सखा गतिः श्रुत्वैतत् वचनं रामः सुग्रीवम् इदमब्रवीत् किन्निमित्तमभूद्वैरं श्रोतुमिच्छामि तत्त्वतः सुखं हि कारणं श्रुत्वा वैरस्य तव वानर आनन्तर्यं विदास्यामि सम्प्रदार्य बलाबलं बलवान् हि ममामर्षः श्रुत्वा त्वामवमानितं वर्धते हृदयोत्कम्पि प्रावृड्वेग इवाम्बसः हृष्टकदय विस्रब्धः यावदारोप्यते धनुः सृष्टच्च हि मया बाणः निरस्तच्च रिपुस्तव एवमुक्तस्तु सुग्रीवः काकुस्तेन महात्मना प्रकर्षमतुलं लेभे चतुर्भिः सह वानरैः ततः प्रकृष्टवदनः सुग्रीवो लक्ष्मणाग्रजे वैरस्य कारणं तत्त्वम् आख्यातुमुपचक्रमे। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे वालिवधप्रतिज्ञा नाम अष्टमः सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।